ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। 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 ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्।
ॐ जपाकुसुं सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् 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 ॐ जपाकुसुं सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्
ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्
ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। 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 ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्।
ॐ जपाकुसुं सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् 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 ॐ जपाकुसुं सङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्
ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्वितीं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्वितीं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्वितीं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्वितीं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्वितीं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्वितीं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्वितीं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्वितीं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्वितीं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्वितीं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्वितीं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्वितीं तमोरिं सर्वपापघ्नं ॐ जपाकुसुम सङ्काशं काश्यपेयमहाद्वितीं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्।